नमस्कारः। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहम् अस्मि डॉक्टर जवाहरलालः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायकाचार्य पदे नियुक्तोऽस्मि। अद्य अस्यां पाठशालायां वयं सांख्यदर्शनस्य उद्भवः विकासश्च इति विषयमधिकृत्य पठामः। तत्र आदौ प्रस्तावना प्रस्तूयते। भारतीयदर्शनम् एकं महार्णवमस्ति। अत्र वैदिक ऋषिभिः साक्षात् अनुभूत आध्यात्मविद्यायाः उपदेशः वर्तते। अस्य भारतीयदर्शनस्य मूलं साक्षात् वेद एव। अतः वेदाः सन्ति भारतीयसंस्कृतेः धर्मदर्शनयोः मूलम्। अतः तत्त्वज्ञानस्य अनुसन्धानाय वेदानां परिशीलनम् आवश्यकम्। दर्शनशास्त्रपरम्परायां षड्वैदिकदर्शनेषु सांख्यदर्शनस्य स्थानम् अत्यन्तमेव विशिष्टं वर्तते। इदं दर्शनं वेदतः एव आरभ्यते। यद्यपि महर्षि कपिलः अस्य दर्शनस्य प्रणेतृत्वेन ख्यातो वर्तते, तथापि अस्य बीजानि वैदिक साहित्ये द्रष्टुं शक्यन्ते। महर्षि प्रणीतेयं धारा एकरूपत्वं गता सती परवर्ती दार्शनिक साहित्यं स्वप्रभावेण अभिभूतम् अकरोत्। न केवलं भारतीय परंपरायाम् अपितु विदेशेषु अपि लब्धप्रतिष्ठा श्रीमद्भगवद्गीता सांख्य प्रभावेण पूरिता वर्तते। प्रकृत्यादि पंचविंशति तत्त्वानां संयुक्तिकं निरूपणम् अस्मिन् शास्त्रे विद्यते। कथमिदं शास्त्रम् उद्भूतं, कथं च विकसितम् इत्येतेषां प्रश्नानां समाधानार्थम् अस्य दर्शनस्य उद्भव विकासात्मकं विवेचनं प्रस्तूयते। सम्यक् ख्यानं संख्या सास्ति अस्मिन्निति सांख्यं। तत्त्वज्ञान विज्ञान समर्थं दर्शनम् इत्यर्थः। सांख्यदर्शनस्य मूलस्रोतः वैदिक साहित्ये संहिता ब्राह्मण ग्रंथेषु उपलभ्यते। विद्वांसः ऋग्वेदस्य पुरुषसूक्तं सांख्यदर्शनस्य मूलस्रोतः स्वीकुर्वन्ति। एवमेव सांख्यदर्शनम् औपनिषद्दर्शनम् इति विदुषां मतं वर्तते। बृहदारण्यकोपनिषदः असंगो ह्ययं पुरुषः कठोपनिषदः पुरुषान्ना परं किंचित् सा काष्ठा सा परा गतिः इत्यादि वाक्येषु सांख्यदर्शनस्य पुरुष सिद्धान्तस्य मूलस्रोतः विद्यमानं वर्तते। श्वेताश्वतरोपनिषद्युक्तेषु अजामेकां लोहित शुक्लकृष्णां बह्वीः प्रजाः सृजमानां स्वरूपाः इत्यादि वाक्येषु सांख्यशास्त्र प्रतिपादितानां सत्वरजस्तमो गुणानां स्वरूपम् अथ च गुणत्रयाणां साम्यावस्था रूप प्रकृतेः स्वरूपं साक्षात् उल्लिखितं वर्तते। अतः वक्तुं शक्यते सांख्यदर्शनस्य मूलस्रोतः वेद एव। ऋषिं प्रसूतं कपिलं यस्तमग्रे इत्यादीनि सांख्य महत्वसूचकानि वाक्यानि वेदेषु उपनिषत्सु चोपलभ्यन्ते। अतः समुपसर्गात् ख्याधातो निष्पन्नः सांख्य शब्दः यस्यार्थः वर्तते गणनया ज्ञातुं योग्यम्। अस्य दर्शनस्य नामकरण संदर्भे उक्तं वर्तते। संख्या प्रकुर्वते चैव प्रकृतिं च प्रचक्षते तत्त्वानि च चतुर्विंशत् तेन सांख्यं प्रकीर्तितं। चर्चा संख्या विचारणा इति अमरकोशे। अतः सांख्यं नाम वैचारिकं शास्त्रम्। अस्य शास्त्रस्य उत्पत्तिः कदा जाता, अस्य कालः कः इति निर्धारणं नैव कर्तुं शक्यते।
सांख्यदर्शनस्य प्राचीनत्वम्। आधुनिकैः विचारकैः महात्मा बुद्धस्य कालेन आचार्याणां कालनिर्धारणं क्रियते। ऐतिहासिकानाम् इदं मतमस्ति यत् वेदाः उपनिषदः च बुद्धात् प्राक् वर्तन्ते। तत्रोपनिषत्सु कुत्रचित् साक्षात् कुत्रचित् च परम्परया सांख्यशास्त्रे तत्त्वानाम् उल्लेखः वर्तते। तथा ही कठोपनिषद्युक्तं वर्तते महता परमाव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किंचित् सा काष्ठा सा परागतिः। अत्र उपनिषद्वाक्ये सांख्यशास्त्रस्य बीजम् उपलभ्यते। श्वेताश्वतरोपनिषदि अपि महर्षि कपिलस्य सांख्यदर्शनस्य उल्लेखः मिलति। अनेन सांख्यदर्शनस्य प्राचीनत्वं बुद्धपूर्वभावित्वं च सूत्रां सिद्ध्यति। वेदेषु उपनिषत्सु बौद्धदर्शने स्मृति इतिहास पुराण भारतादिषु च सांख्यदर्शनस्य उल्लेखः प्राशस्त्येन विलोक्यते। एतेन सांख्यदर्शनस्य प्राचीनत्वं सूत्रां सिद्ध्यति। सांख्यशास्त्रमपि तत्र उपनिषत् नाम्ना समुल्लिखितं वर्तते। नित्यो नित्यानां चेतनश्चेतनानाम् एको बहूनां यो विदधाति कामान् तत्कारणं सांख्ययोगाधिगम्यं ज्ञात्वा देवं मुच्यते सर्वपापैः। महर्षि व्यास विरचिते महाभारतेपि सांख्यशास्त्रस्य प्रशंसा दृश्यते। तत्र उक्तं नास्ति सांख्य समं ज्ञानं नास्ति योग समं बलम्। अतः तत्र उद्घोषितं वर्तते अखिलमेव तत्त्वज्ञानं सांख्यगतमेव। अग्रे पुनः उक्तं लोके यदि हास्ति किंचित् सांख्यगतं तच्च महन् महात्मन्। महाभारतस्य सारभूतायां श्रीमद्भगवद्गीतायां सांख्यशास्त्रं समादरेण सम्मुलिखितं वर्तते। तथा ही एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु एकं सांख्यं च योगं च यः पश्यति स पश्यति। सांख्यपदस्य अर्थम् आचार्य शंकरः करोति गीताभाष्ये सांख्ये परमार्थ वस्तु विवेक विषये इति। महाभारतेपि सांख्ये सम्यक् ख्यायते प्रकथ्यते वस्तुतत्त्वम् अनया इति सांख्या उपनिषत्। तत्र विदिते सांख्ये औपनिषदः ब्रह्मणि विषये इति श्रीमद्भगवद्गीतायां सांख्यकर्ता महर्षि कपिलः सिद्धत्वेन स्मृतः सिद्धानां कपिलो मुनिः। सांख्यदर्शनस्य ऐतिह्यं वैदिकदर्शनेषु सांख्यदर्शनस्य स्थानं प्रमुखं प्रथमं च वर्तते। यतो हि इदं दर्शनं वेदेन साक्षात् संबध्नाति। अस्य दर्शनस्य प्रणेता महर्षि कपिलः वर्तते। वैदिकग्रन्थेषु उपनिषत्सु च सांख्यशास्त्रस्य प्रवर्तकत्वेन महर्षि कपिलस्य उल्लेखः विद्यते। यद्यपि संस्कृतवाङ्मये कपिलनाम्ना नैके आचार्याः उपलभ्यन्ते। कस्याचार्यस्य सांख्यशास्त्रेण सह सम्बन्धः अस्ति इति निर्णयः क्लेशकरः विद्यते। तथापि श्रीमद्भागवते कपिलः विष्णोः अवतारभूतः उक्तः। कल्पभेदेन कपिलः क्वचित् अग्निरूपेण वर्णितः। उक्तं हि महाभारते अग्निः स कपिलो नाम सांख्ययोग प्रवर्तकः। महाभारते वायुपुराणे कपिलस्य उल्लेखः अग्निदेवतावताररूपेण ज्ञानिनामग्रजः आदित्यरूपेण च स्मृतः। आदित्यसंज्ञः कपिलस्त्वग्रजो अग्निरिति स्मृतः। श्रीमद्भागवत पुराणानुसारं कर्दम देवहूतिभ्याम् उत्पन्नः महर्षि कपिलः सांख्यशास्त्रस्य प्रणेता वर्तते इत्यपि प्रतीयते। तथा ही अयं सिद्धः गणाधीशः सांख्याचार्यैः सुसम्मतः लोके कपिलः इत्याख्यो मन्यते कीर्तिवर्धितः। बुद्धचरितेपि कपिलः प्रजापतिरूपेण
उल्लिखितः वर्तते। सशिष्यः कपिलश्चेह प्रतिबुद्ध इति स्मृतः, सपुत्रः प्रतिबुद्धश्च प्रजापतिरिह उच्यते। एवमेव आचार्य गौड़पादः अपि वदति, सनकश्च सनन्दश्च तृतीयश्च सनातनः आसुरिः कपिलश्चैव वोढुः पंचशिखस्तथा। इत्येते ब्राह्मणाः पुत्राः सप्त प्रोक्ता महर्षयः इत्यादिभिः कपिलस्य प्रजापतिरूपेण उल्लेखं करोति। विष्णोः अवतारभूतः यो हि कपिलः स एव सांख्यशास्त्रस्य प्रवर्तकः इत्यत्रैव विदुषां मतं स्थीयते। स च कपिलः कर्दम देवहूत्योः पुत्रः आसीत्। स्वमातुश्च देवहूतेः आत्मज्ञानाय सांख्यशास्त्रम् उपदिदेश इति। इदानीं सांख्यदर्शन साहित्यस्य परिचयः। सांख्यसूत्रं, तत्त्वसमाससूत्रं, सांख्यकारिका च सांख्यदर्शनस्य साहित्यं प्रायशः एतेषामेव टीका भाष्य वृत्तिरूपेण निर्मितमस्ति। यतो हि आचार्य अनिरुद्धात् प्राग्वर्ती सांख्यसूत्रीयं भाष्यं नोपलभ्यते। कपिलप्रणीत सांख्यसूत्रोपरि त्रयः टीकाग्रन्थाः विद्यन्ते। प्रथमं तावत् अनिरुद्धवृत्तिः। इदम् अनिरुद्धसूत्रं सांख्यप्रवचनसूत्रमपि उच्यते। तथा हि उक्तं वृत्तिकृता अनिरुद्धेन सांख्यसूत्रस्य धीमता। द्वितीयं सांख्यसूत्रोपरि आचार्य विज्ञानभिक्षोः सांख्यप्रवचन भाष्यं वर्तते। भाष्यसारः विज्ञानभिक्षुकृत सांख्यप्रवचन भाष्यस्य सारः वर्तते, यस्य कर्ता नागेशभट्टः। तृतीयश्च वृत्तिसारः। सांख्यसूत्रोपरि या अनिरुद्धवृत्तिरस्ति तस्याः अनिरुद्धवृत्तेः वृत्तिसारः अर्थात् अनिरुद्धवृत्तेः सारः वर्तते, यस्य कर्ता महादेव वेदांती वर्तते। सांख्यवृत्तिः। इयं सांख्यवृत्तिः सांख्यकारिकायाः प्राचीना व्याख्या वृत्तिः वा वर्तते। विद्वांसः वदन्ति यत् अस्य ग्रन्थस्य कर्ता श्रीमदीश्वरकृष्णः एव। सम्प्रति तु अस्य कर्तुः नाम नोपलभ्यते। सांख्यवृत्तौ 170 कारिकाः यावदेव भाष्यं वर्तते। सांख्यसप्ततिवृत्तिः। इयं सांख्यसप्ततेः टीका वर्तते। अयं ग्रन्थः अतिप्राचीनः। सांख्यसप्ततिवृत्तिः माठर्वृत्तिवदेव वर्तते। संभवतः माठर्वृत्तिः अस्यैव ग्रन्थस्य सांख्यसप्ततिवृत्तेः विस्तारभूतः वर्तते। माठर्वृत्तिवद् अस्मिन् ग्रन्थेपि 63 कारिकाः सन्ति। तत्त्वसमाससूत्रस्य अज्ञातकर्तृकः एकः टीकाग्रन्थः वर्तते, सर्वोपकारिणी नामकः। सांख्यसूत्रविवरणम् इत्यपि अज्ञातकर्तृका तत्त्वसमासस्य टीका वर्तते। तत्त्वयथार्थदीपनं विज्ञानभिक्षोः शिष्येण भावागणेशेन कृतस्य तत्त्वसमासस्य टीकाग्रन्थः वर्तते। आचार्य विज्ञानभिक्षुकृत सांख्यसारस्य टीका आचार्य रमाशंकर भट्टाचार्यस्य तत्त्वयथार्थदीपनं वर्तते। सांख्यतत्त्वविवेचनं तत्त्वसमासस्यैव टीका वर्तते, यस्य कर्ता आचार्य क्षेमेन्द्रः वर्तते। सांख्यतत्त्वालोकः। आचार्य हरिहरानंद अरण्यकृत सांख्ययोग सिद्धांत प्रतिपादकः अयं स्वतन्त्रः ग्रन्थः वर्तते। एवमेव सांख्यचंद्रिका ग्रन्थस्य रचनाकारः वर्तते विद्वद्वरेण्य नारायणतीर्थः। अयमपि स्वतन्त्रः ग्रन्थः वर्तते। सांख्यतरुवसन्तः। अयं ग्रन्थः मुडुम्ब नरसिंहस्वामिनः स्वतन्त्रकृति वर्तते। अस्य उल्लेखः आचार्य एस सूर्यनारायण शास्त्रिणः सांख्यकारिकायाः भूमिकायां वर्तते। श्रीमद् ईश्वर कृष्णः
श्रीमदीश्वर कृष्णस्य सांख्यकारिका सम्प्रति आधुनिके युगे सांख्य सिद्धांत प्रतिपादकः प्रामाणिकः ग्रन्थः वर्तते। सांख्य दर्शनस्य इतिहासे श्रीमदीश्वर कृष्णस्य नाम समादरेण स्मृतिपथं नीयते। यद्यपि अस्य सम्बन्धे अद्यत्वेपि नितान्तम् अधिगम्यते, तथापि विद्वत्सु बहवः मतभेदाः सन्ति। अनेन एवम् आभासते यत् ईश्वरकृष्णः सांख्यदर्शनस्य विवरणं पुनरपि प्रकाशयितुं सांख्यकारिकां प्रणीतवान्। बौद्धभिक्षुणा परमार्थेन सुबन्धुचरितस्य रचनया सार्धमेव सांख्यकारिकायाः अनुवादः चीनी भाषायाम् अपि कृतः, यस्य नाम सुवर्णसप्ततिः, कनकपद्धतिसप्ततिः, हिरण्यसप्ततिः वा वर्तते। अस्य ग्रन्थस्य वैशिष्ट्यमिदं यत् इदानीं सांख्यशास्त्रीयाः येऽपि ग्रन्थाः सन्ति तेषु आचार्यविज्ञानभिक्षोः सांख्यसारं विहाय न कोऽपि मौलिकः ग्रन्थः उपलभ्यते। प्रामाणिकरूपेण अन्येऽपि ये ग्रन्थाः ते टीकाभूताः एव। सांख्यकारिकायाः प्राचीनटीकासु युक्तिदीपिका महत्वपूर्णा वर्तते। यद्यपि आचार्याः इमां टीकां श्रीमदीश्वरकृष्णस्य रचनां स्वीकुर्वन्ति, केचञ्च अज्ञातकर्तृकां वदन्ति। युक्तिदीपिकायां कारिकाणां सूत्ररूपेण विभाजनं विधाय तेषां पृथक् पृथक् व्याख्यानं वर्तते। युक्तिदीपिकायां कारिकाः चतुर्षु प्रकरणेषु विभक्ताः सन्ति। प्रथमे प्रकरणे 14 कारिकां यावत्, द्वितीये प्रकरणे 21 कारिकां यावत्, तृतीये प्रकरणे 22 कारिकातः 45 कारिकां यावत्, अवशिष्टाः कारिकाः चतुर्थे प्रकरणे वर्तन्ते। प्रत्येकं प्रकरणम् आहनिकेषु विभक्तं वर्तते। अस्य टीकाग्रन्थस्य इदमपि वैशिष्ट्यं वर्तते यत् अत्र प्राचीनसाङ्ख्याचार्याणां मतमपि सङ्कलितं वर्तते। वार्षगण्यस्य मतस्य परिचयोऽपि अस्मिन् ग्रन्थे वर्तते। सम्प्रति वार्षगण्यस्य न कापि कृतिरुपलभ्यते। एवमेव विन्ध्यवासी, पौरिक, पंचाधिकरणादीनाम् आचार्याणां मतानि अपि अस्मिन् ग्रन्थे प्राप्यन्ते। इदं द्वितीयम् अन्यदपि वैशिष्ट्यं वर्तते यत् अहङ्कारस्योत्पत्तिः महतः भवति सांख्यसिद्धान्ते, परन्तु विन्ध्यवासीनां मते पंचतन्मात्राणाम् उत्पत्तिरपि महतः एव प्रतिपादिता वर्तते। युक्तिदीपिकायां विन्ध्यवासिनः मतम् एवं प्रदर्शितं वर्तते। महतः षड्विशेषाः सृज्यन्ते तन्मात्राणि अहङ्कारश्चेति विन्ध्यवासी मतम्। एवमेव पंचाधिकरणस्य इन्द्रियाणां भौतिकत्वं प्रतिपादितं वर्तते। तथा ही भौतिकानि इन्द्रियाणि इति पंचाधिकरणस्य मतं। सांख्यसाहित्यस्य विकासे युक्तिदीपिकायाः अत्यन्तमेव महत्वपूर्णं स्थानं वर्तते। सांख्यदर्शनस्य प्राचीनाचार्याणाम् उल्लेखः युक्तिदीपिकायां वर्तते। एवमेव सांख्यकारिकायाः अपरा टीका वर्तते जयमंगला। अयं ग्रन्थः आचार्य शंकर नामकस्य आचार्यस्य वर्तते। अयं ग्रन्थः संक्षिप्तः किन्तु सांख्यदर्शन साहित्ये अतीव महत्वपूर्णः वर्तते। सांख्यकारिकायाः अन्यः व्याख्याग्रन्थः वर्तते गौडपादभाष्यम्। आचार्य गौडपाद विरचितः अयं प्रसिद्धः टीकाग्रन्थः वर्तते। अस्य समयः षष्ठ शताब्दी स्वीक्रियते। अयं ग्रन्थः सांख्यकारिकायाः
नवषष्ठिकारिकोपरि टीका वर्तते। यथा सुवर्णसप्तति शास्त्रे सप्ततत्त्वात्मक सूक्ष्म शरीरस्य अवधारणा वर्तते, तथैव अस्मिन् ग्रन्थेपि मिलति। अत्र तु अष्टौ तत्त्वात्मक सूक्ष्म शरीरस्य चर्चा विद्यते। माठर्वृत्तिरपि सांख्यकारिकायाः महत्वपूर्णः टीकाग्रन्थः वर्तते। इयं सर्वप्राचीना टीका वर्तते। परवर्तिभिः आचार्यैः अस्य टीकाग्रन्थस्य उल्लेखः कृतः वर्तते। अत्र सांख्यकारिका सांख्यसप्तति नाम्ना व्यवह्रियते। आचार्याः इत्थमपि वदन्ति यत् माठर्वृत्तिः सांख्यसप्ततिवृत्तेः एव विस्तारः वर्तते। सांख्यतरुवसन्तः सांख्यकारिकायाः अर्वाचीना व्याख्या वर्तते। इदं व्याख्यानं सांख्यवेदान्तदर्शनयोः समन्वयात्मकं वर्तते। तथा हि उक्तं सांख्यतरुवसन्ते पुरुषः एकः सनातनः स निर्विशेषः चितिरूपः पुमान् अविविक्तः संसारपालकश्चेति द्विकोटिस्थो वर्तते। विविक्तः परमः पुमान् एक एव स आदौ सर्गमूलनिर्वाहाय ज्ञानेन विभक्तोपि इच्छया अविविक्तो भवति। अस्य कर्ता वर्तते मुडुम्ब नरसिंहस्वामी। सांख्यकारिकायाः अपरा टीका वर्तते आचार्यवाचस्पति मिश्रकृत सांख्यतत्त्वकौमुदी। वैदिक दर्शनेषु लब्ध प्रतिष्ठ मनीषी आचार्य वाचस्पति मिश्रः एभिः आचार्यैः सांख्यकारिकोपरि अतीव गभीरा वैदुष्य विपुला युक्तिपूर्णा च तत्त्वकौमुदी नाम्नी टीका कृता। इयं टीका संदिग्धस्थलेषु सांख्यसिद्धान्तानां प्रामाणिकं तथ्यम् उपस्थापनाय अत्यन्तोपयोगी वर्तते। तत्र आचार्यैः तत्तत् सिद्धान्तानां निष्पक्षभावेन समर्थनं कृतं। सांख्यकारिकायाम् अनेकेषु स्थलेषु विप्रतिपत्तिसत्त्वेपि प्रतिपाद्य विषयस्य अतीव वैदुष्यपूर्णं सिद्धान्तमाश्रित्यैव व्याख्यानं कृतम्। आचार्य मिश्रस्य इदमेव वैशिष्ट्यं पाठकानां हृदयं सुश्रद्धं करोति। आचार्य वाचस्पति मिश्राः न केवलं सांख्यशास्त्रस्य अपितु षड्दर्शनशास्त्रस्य व्याख्यातृरूपेण प्रसिद्धाः सन्ति। दार्शनिक जगति तेषां यद् अवदानं तस्य निर्वचनं कर्तुं नैव शक्यते। सांख्यतत्त्वकौमुदीकारः वाचस्पतिमिश्रः सर्वेषु शास्त्रेषु पारङ्गतः सन्नपि यस्मिन् कालावच्छेदेन यस्य शास्त्रस्य विवेचनं करोति तस्मिन् काले तस्यैव शास्त्रस्य महात्म्यम् उपवर्णयति। अथ च तस्मिन् काले तस्यैव शास्त्रस्य रहस्योद्घाटने पूर्णनिष्ठया तत्पराः आसन्। यत्र कुत्रचिदपि शास्त्राणां विप्रतिपत्तिः यदि स्यात् तत्र तच्छास्त्रे जिज्ञासूनां पाठकानां हृदयं बुद्धिं वा नैव उद्भ्रामयन्ति स्म। सांख्यकारिकायाम् अनेकेषु स्थलेषु एतादृशाः प्रसङ्गाः सन्ति यत्र आचार्यवाचस्पतिमिश्रस्य साक्षात् विप्रतिपत्तिसत्त्वेपि न कुत्रचिदपि तैः स्वविप्रतिपत्तिः प्रदर्शिता। सांख्यसिद्धान्तानां येन क्रमेण निरूपणमस्ति तेनैव क्रमेण आचार्यैः तत्त्वानां यद्व्याख्यानं यद्व्यवस्थापनं विहितं तद् निश्चितरूपेण वाचस्पतिमिश्रकृते महद्गौरवाय येन अन्यत्र कुत्रचिदपि न्यायवेदान्तादिशास्त्रेषु
सर्वतंत्र स्वतंत्र वाचस्पति मिश्रस्य इयं परंपरा विद्यते एव। संप्रति सांख्य शास्त्र प्रतिपादितानां तत्वानां ज्ञान साधनः प्रामाणिकश्च एकः एव ग्रंथः वक्तुं शक्यते, स च ग्रंथः श्रीमदीश्वर कृष्ण कृता सांख्यकारिका वर्तते। तत्रापि वाचस्पति मिश्रस्य पांडित्यपूर्णं सांख्य तत्व कौमुदी व्याख्यानं तत्तु अद्वितीयमेव। षड्दर्शन व्याख्यात्री रूपेण समग्रेपि दर्शन कानने सर्वतंत्र स्वतंत्र इति उपाधिना विभूषितः विश्रुतः नैयायिकः आचार्य उदयनः न्याय तात्पर्य परिशुद्धौ एकेन श्लोकेन वाचस्पति मिश्रं प्रति आदरं प्रकटीचकार। मातः सरस्वती पुनः पुनरेष नत्वा बद्धांजलिः किमपि विज्ञापयाम्येव हि वाक्चेतसोर्मम तथा भव सावधान वाचस्पतेर्वचसि न स्खलतो यथैते। तत्त्वकौमुद्याः वैशिष्ट्यं तु अनेन एव सिद्ध्यति यत् अस्य नैके व्याख्या ग्रंथाः सन्ति। तथा हि आचार्य वंशीधर मिश्र कृतः तत्त्वविभाकरः अयं टीका ग्रंथः संभवतः 50 ईस्वीये वर्षे रचिता अभवत्, परंतु अस्य प्रकाशनम् 19 ईस्वीये वर्षे जातम्। द्वितीयः तत्त्वकौमुद्याः व्याख्याग्रन्थः वर्तते भारतीयतिकृतः, यो हि बाबू कौलेश्वर सिंह पुस्तक विक्रेता वाराणसीतः प्रकाशितः वर्तते। आवरण वारिणी नामकः सांख्य तत्त्वकौमुद्याः टीकाग्रन्थः अपि एकः श्रूयते वर्तते च। अयं ग्रन्थः महामहोपाध्याय कृष्णनाथ न्याय पंचानन विरचितः वर्तते। अपरः ग्रन्थः विद्वत्तोषिणी नामकः टीका ग्रन्थः वर्तते, यो हि मूलतः अपूर्णः वर्तते। गुणमयी नामकः अपि सांख्य तत्त्वकौमुद्याः एकः अपरः टीका ग्रन्थः वर्तते। अयं ग्रन्थः अपि सांख्य तत्त्वकौमुद्याः एव टीका वर्तते। अयं च ग्रन्थः महामहोपाध्यायेन श्री रमेशचंद्रेण तर्कतीर्थेन रचितः वर्तते। अपरश्च एकः टीकाग्रन्थः पूर्णिमाख्यः। अयं पूर्णिमाख्यः टीकाग्रन्थः आचार्य पंचानन तर्करत्नस्य कृतिः वर्तते। एवमेव सांख्य तत्त्वकौमुद्याः किरणावली नामकः अपि एकः टीकाग्रन्थः वर्तते। अयं किरणावली नामकः ग्रन्थः व्याख्याग्रन्थः आचार्य श्री कृष्णवल्लभाचार्येण कृतः, अर्थात सांख्य तत्त्वकौमुद्याम् उपरि प्रभा नामकः टीकाग्रन्थः अपि वर्तते। डॉक्टर आद्याप्रसाद मिश्रेण अयं ग्रन्थः प्रणीतः। अयमपि ग्रन्थः अतीव प्रसिद्धः वर्तते। अपरः एकः टीकाग्रन्थः वर्तते तत्त्वप्रकाशिका टीका, यस्य कर्ता वर्तते आचार्य गजानन शास्त्री मुसलगांवकरः। अयम् आचार्यः प्रसिद्धमीमांसकः आसीत्। अपरः टीकाग्रन्थः आचार्य शिवनारायण शास्त्रिणा कृतः सांख्य तत्त्वकौमुद्याः सारबोधिनी नामकः टीकाग्रन्थः वर्तते। आचार्य हरिराम शुक्लेनापि सांख्य तत्त्वकौमुद्याम् उपरि सुषमाख्या टीका विरचिता। एवं क्रमेण सांख्य तत्त्वकौमुद्याः उपरि अनेके टीकाग्रन्थाः वर्तन्ते। अनेनैव अस्य सांख्य तत्त्वकौमुदी नामकस्य व्याख्याग्रन्थस्य महत्त्वं स्पष्ट्यते प्रामाण्यते च। एवं क्रमेण सांख्यशास्त्रस्य साहित्यानाम् उद्भवः विकासश्च मया उपस्थापितः।
इदानीं विषय संग्रहः प्रस्तूयते। वयं जानीमः यत् भारतीय दर्शनानां चरमं लक्ष्यं वर्तते सर्वेषां प्राणिनां त्रिविध दुःखेभ्यः ऐकान्तिकात्यन्तिक निवृत्तिः। दुःखानां ऐकान्तिकात्यन्तिक निवृत्तिः कथं स्यात् इति जिज्ञासा निराकरणाय सर्वेषां भारतीय दर्शनानां प्रवृत्तिः भवति। स्मृति पुराणानां प्रवृत्तिरपि एतदर्थमेव भवति। तत्र सांख्यदर्शने दुःखानाम् एकान्तिकात्यन्तिक निवृत्तये विवेकख्यातिः प्रकृतिपुरुषयोः भेदज्ञानम् उपदिष्टं वर्तते। श्रुति स्मृति पुराणानां प्रवृत्तिरपि एतदर्थमेव भवति। तत्र सांख्यदर्शने दुःखानाम् ऐकान्तिकात्यन्तिक निवृत्तये विवेकख्यातिः नाम प्रकृतिपुरुषयोः विवेकज्ञानम् उपदिष्टं वर्तते। उपनिषत् पुराण श्रीमद्भगवद्गीतादिषु सांख्यदर्शनस्य अस्य महात्म्यम् आकलनाय ऋषिभिः महर्षि व्यासेन भगवता श्रीकृष्णेन च विवेकख्यातेः उपदेशः कृतः। तत्तत्शास्त्रेषु सांख्यदर्शन साहित्यस्य कपिलादारभ्य परवर्ती साहित्यं यावत् सांख्यशास्त्रीय सिद्धान्तानां प्रचार प्रसाराय शास्त्राणां प्रणयनं केन क्रमेण जातम् इति अत्र अस्मिन् पाठे अस्माभिः अधीतम्। अस्य शास्त्रस्य प्रणयनस्य प्रवर्तनस्य अपि इदमेव उद्देश्यं वर्तते यत् कथं जनानां त्रिविध दुःखेभ्यः निवृत्तिः स्यात्। अतः अस्मिन् शास्त्रे तेषां तत्त्वानाम् उपदेशः येषां ज्ञानेन दुःखेभ्यः एकान्तिकात्यन्तिक निवृत्तिः स्यादिति। तत्र आचार्यैः कपिलसूत्रोक्त तत्त्वानां सिद्धान्तानां कथं व्यापक विचारः प्रकटितः तत्रापि आचार्य विज्ञान भिक्षोः सांख्य प्रवचन भाष्यादारभ्य सांख्य तत्व कौमुद्याः विविध टीकां यावत् सांख्य सूत्रस्य प्रवचन भाष्यस्य वा रहस्यं स्फोरितं तेषां सर्वेषां सांख्य साहित्यानामत्र याथातथ्यमाकलनम् अस्माभिः कृतं। सांख्य साहित्यस्य उद्भव विकास विषयकः अयं पाठः भवतां ज्ञान संवर्धने सहायकः भविष्यति इति विश्वासेन अत्रैव विरमामि। शुभं भवतु। धन्यवादः। नमस्कारः।